शरस्य पितरं पर्जन्यं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं मित्रं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं वरुणं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं चन्द्रं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं सूर्यं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति यदान्त्रेषु गवीन्योर्यध्वस्तावधि संश्रुतम् देवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् प्रतेभिनद्भिमेहनं वर्त्रं वेशन्त्या इव देवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् विशीतन्ते वस्तिबिलं समुद्रस्योदधेरिव देवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् यथेषुका परापतदवसृष्टाधिधन्वनः देवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् ॐ विद्मा शरस्य पितरं पर्जन्यं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं मित्रं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं वरुणं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं चन्द्रं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति विद्मा शरस्य पितरं सूर्यं शतवृष्ण्यम् तेनाते तन्वे शङ्करं पृथिव्यान्ते निषेचनं बहिस्ते अस्तु बालिति यदान्त्रेषु गवीन्योर्यध्वस्तावधि संश्रुतम् एवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् प्रतेभिनद्भिमेहनं वक्त्रं वेशन्त्या इव एवाते मूत्रं मुच्यतां बहिर्बालिति सर्वकम् विशीतन्ते वस्तिबिलं समुद्रस्योदधेरिव एवाते मूत्रं
मुच्यताम् बहिर्बालिति सर्वकम् यथेषु कापरापातदवसृष्टाधिधन्वानः एवाते मूत्रम् मुच्यताम् बहिर्बालिति सर्वकम्। ॐ